अथ क्रीडावार्तासु FIH ओलम्पिक क्वालिफायर्स इत्यस्य उपान्त्यचक्रीयस्पर्धायां भारतीय महिला हॉकी दलम् अद्य स्यात् सम्मुखीनं जर्मनी दलविरुद्धम्। अद्य रांचीनगर्यां तावत् भारतीयदलेन इतः पूर्वम् इटली दलं पराजित्य कृतः प्रवेशः। विजयेन सह एव भारतीयं दलं प्रतियोगितायाम् ओलम्पिक इत्यत्र स्यात् प्रविष्टम्। बेंगलुरुनगरे क्रीडितायां तृतीय 20-20 स्पर्धायां भारतेन पराजितम् अफगानिस्तानदलम्। सुपर ओवर इत्यस्य द्वितीये क्रमे तावत् भारतेन आप्तः जयः। रोहित शर्मा स्पर्धा पुरुषः चितः, अथ शिवम दुबे इत्यसौ प्रतियोगिता पुरुषः चितः जातः। अभिवादये, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य आभासीय माध्यमेन विकसित भारत संकल्पयात्रायाः लाभार्थिभिः सह संवादं कुर्यात्। प्रधानमंत्री एतस्मिन् अवसरे उपस्थितान् जनान् अपि सम्बोधयेत्। कार्यक्रमे अशेषदेशात् विकसित भारत संकल्पयात्रायाः सहस्रशः लाभार्थिनः सम्मिलिताः भवेयुः। कार्यक्रमे केन्द्रीयमन्त्रिणः, सांसदाः, विधायकाः, स्थानीयस्तरीयाः प्रतिनिधयः च सम्मिलिताः भविष्यन्ति। प्रधानमंत्री नवंबर मासस्य 15 दिनाङ्के विकसित भारत संकल्पयात्रारम्भात् परम् अधुना सम्पूर्ण देशे विकसित भारत संकल्पयात्रायाः लाभार्थिभिः सह नियमितरूपेण संवादं करोति। एतदतिरिक्तं प्रधानमंत्री गतमासे वाराणसी यात्रावधौ अनारतं दिवसद्वयं यावत् लाभार्थिभिः सह परस्परं संवादं कृतवान्। सम्पूर्ण देशे विकसित भारत संकल्पयात्रा प्रचाल्यते। विकसित भारत संकल्पयात्रायां भागग्रहीतॄणां संख्या तावत् 15 कोटितः अधिका जाता अस्ति। प्रधानमंत्री नरेंद्र मोदी केरल राज्यस्य कोच्चि नगरे भाजपा दलस्य शक्तिकेन्द्र प्रभारी सम्मेलनं सम्बोधितवान्। प्रधानमंत्री केरल राज्यस्य भाजपा कार्यकर्तॄणाम् उत्साहं श्लाघितवान्। प्रधानमंत्री विपरीत परिस्थितिपुरस्सरं दलस्य पताकायाः शीर्षे स्थापनार्थं राज्यस्य भाजपा दलस्य कार्यकर्तॄन् प्रशंसितवान्। प्रधानमन्त्रिणा उक्तं यत् भाजपा दलेन निर्धनानां जीवनं सरलीकर्तुं महत्त्वपूर्णपदक्षेपाः विहिताः। प्रधानमन्त्रिणा अत्र कथितं यत् कांग्रेस दलं निर्धनतायाः अपसारणस्य आलापमात्रं करोति। तत्रैव भाजपा दलेन स्वीयकार्यकाले कोटिशः जनाः वस्तुतः निर्धनतायाः विमुक्ताः। प्रधानमन्त्री उक्तवान् यत् गतनववर्षेषु 25 कोट्यधिकाः भारतीयाः निर्धनतायाः मुक्ताः अभवन् इति। अयोध्यानगर्यां श्रीरामजन्मभूमिस्थाने निर्मितस्य श्रीराममन्दिरे रामविग्रहस्थापनसम्बद्धस्य जनवरी मासस्य 22 दिनाङ्के अनुष्ठास्यमानस्य प्राणप्रतिष्ठामहोत्सवस्य अन्तर्गतं सर्वाणि आयोजनादीनि आरब्धानि सन्ति। जनवरी मासस्य 16 दिनाङ्कतः आरब्धस्य अनुष्ठानस्य तावत् ह्यः द्वितीयः दिवसः आसीत्। ह्यः प्राणप्रतिष्ठापनपरस्य द्वितीयदिने अपराह्णे सरयूनद्याः जलयात्रा आरब्धा। जलेन नवसङ्ख्याकान् कलशान् सम्पूर्य आचार्यादयः सरयूनद्याः सहस्रधाराघट्टतः रामजन्मभूमिपरिसरे अनुष्ठानार्थं निर्मितं मण्डपं प्राप्तवन्तः। अत्रैव यजमानेन अनिलमिश्रेण तावत् जलयात्रा, तीर्थपूजनं, ब्राह्मणवटुककुमारी सुवासिनी वर्धिन्यादिपूजनं विधिपूर्वकं ह्यस्तने अपराह्णे 1:30 सम्पादितम्। तेन सरयूतटे सपत्नीकपूजनमपि सश्रद्धम् अनुष्ठितम्। स्विट्जरलैंड देशस्य दावोस इत्यत्र विश्वार्थिकमञ्चे भारतीय रिजर्व बैंक इत्येतत् पक्षतः उक्तं गतं यत् प्रवर्तमाने वित्तवर्षे भारतीयार्थव्यवस्था 7% अधिकमित्या प्रवर्धेत इति। भारतीय रिजर्व बैंक इत्यस्य अनुशासकः शक्तिकान्तदासः उक्तवान् यत् आगामिषु वर्षेषु भारतस्य विकासगतिः समाना एव स्थास्यति इति। नवदिल्लीस्थ नौरोजी नगरे विश्व व्यापार केन्द्रे केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः सहकारी समितीनां केन्द्रीय निबन्धकस्य कार्यालयस्य नवीन भवनस्य उद्घाटनं कृतवान्। एतस्मिन् अवसरे सम्बोधयन् सहकारिता मन्त्री प्रतिपादितवान् यत् कालान्तरेण सहकारी संस्थानां सुदृढीकरणाय महत्त्वपूर्णाः पदक्षेपाः विहिताः सन्ति इति। सः वदत् यत् देशस्य अर्थव्यवस्थायां सहकारितायाः वयं बृहत्तरां भूमिकां सुनिश्चितां करिष्यामः। प्रधानमन्त्रिणः नरेंद्र मोदिनः ग्रामे वडनगरे पुरातत्त्वीयोत्खननक्रमे प्रायः 28 वर्षपुरातनग्रामस्य
प्रमाणानि प्राप्तानि सन्ति। एतत् उत्खननं गुजरातस्य वडनगरे भारतीय प्रौद्योगिकी संस्थान खड़गपुरस्य नेतृत्वे प्रचलदासीत्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः ग्रामे वडनगरे प्राप्तस्य 28-शतवर्षपुरातनग्रामस्य अवशेषान् आधृत्य IIT खड़गपुरस्य भूविज्ञानस्य भूभौतिकशास्त्रस्य च प्राध्यापकः डॉक्टर अनिन्द्य सरकारः अवदत् यत् भारतीयपुरातत्त्वसर्वेक्षणेन सह वयं 16अधिक-द्विसहस्रतमाब्दात् कार्यं कुर्वन्तः स्मः। सः अवदत् यत् वडनगरस्य इतिहासः अतीव पुरातनः अस्ति। अत्र उत्खननसमये 7 सांस्कृतिकस्तराः दृष्टिगताः अपि। प्राचीनतमः मानवनिवासः 28-शतवर्षप्राक्तनः इति तावत् प्रतीयते। केन्द्रीय मंत्री हरदीप सिंह पुरी दावोस इत्यत्र विश्वार्थिकमञ्चस्य वार्षिकोपवेशनावधौ अकर टेक्नोलॉजी USA इत्यस्य अध्यक्षेण मुख्यकार्यकारिणा ओविंद एरिक्सन इत्येतेन सह मेलनविषये सामाजिकपटले X इत्यत्र लिखितवान्। अकर इति औद्योगिकनिवेशसमवायः अस्ति। एषः समवायः तावत् तैलवातीन्धनोद्योगार्थम् अभियान्त्रिकीं संरचनाम् उत्पादनप्रणालीं सेवाः च प्रददाति इति। केन्द्रीय मंत्री अनुराग सिंह ठाकुरः कांग्रेस दलम् आलक्ष्य सव्यङ्ग्यमुक्तवान् यत् श्रीरामस्य अपमानेन कांग्रेस दलं रामभक्तान् अपि आहतवत्। ठाकुरः अवदत् यत् अधुना कांग्रेस नेतारः अपि राहुल गान्धेः वचनं न शृण्वन्तः सन्ति। अन्ते राहुल गान्धिः अपि श्रीरामस्य शरणम् आगमिष्यति इति तदीय वक्तव्यम्। श्रीराम जन्मभूमितीर्थक्षेत्रन्यासस्य सदस्यः अतः निर्मोही अखाड़ा इत्यस्य महन्त इत्येतत्पदासीनः दिनेन्द्रदासः अथ पूजकः सुनीलदासः च अयोध्यायां राममन्दिरस्य गर्भगृहे ह्यः पूजनम् अनुष्ठितवन्तौ। अयोध्यामन्दिरम् एतत् विश्वशान्तिकेन्द्रं सिद्धं भविष्यति इति ताभ्यां प्रतिपादितम्। तदनुसारेण रामविग्रहस्य प्रवेशः तत्र मन्दिरे शुभमुहूर्ते भविष्यति इति। जनवरी मासस्य 22 दिनाङ्के अनुष्ठास्यमानाय प्राणप्रतिष्ठामहोत्सवाय सम्पूर्णः देशः राममयः संवृत्तः अस्ति। एतस्मिन् क्रमे कर्णाटकस्य बेलागवी इत्यतः भाजपा इत्येतस्य दलस्य नेता अभय पाटिलः समर्थकैः सह राममन्दिरस्य प्राणप्रतिष्ठासमारोहे वितरणार्थं 4 लक्षसङ्ख्याकानां लड्डूकानां व्यवस्थापनं कृतवान्। मैसूरु स्थितात् गुज्जेगौडानपुरा इत्येतस्मात् खनिक्षेत्रात् रामविग्रहस्य निर्माणार्थं कृष्णशिला उत्खनिता आसीत्। यथा सर्वैः ज्ञातमेव तावत् तस्मिन् खनिक्षेत्रे पूजनतत्परः जनानां समूहः आगम्यमानः आलक्ष्यते। अत्र आगत्य भक्ताः वदन्ति यत् अत्रत्य शिलातः अरुणयोगिराजः रामविग्रहं निर्मितवान्, अतः ते एतस्मिन् स्थाने दिव्यतायाः अनुभवं कुर्वाणाः सन्ति इति। अयोध्यायां श्रीरामजन्मभूम्यां भगवतः श्रीरामस्य बालस्वरूपस्य प्राणप्रतिष्ठाम् आलक्ष्य सर्वेषु जनेषु महान् उत्साहः दरीदृश्यते। छात्रः भवतु आचार्यः वा सर्वे अपि संस्कृतानुरागिणः सोत्साहं यथायथं स्वीयं योगदानम् आचरन्तः सन्ति। एतदवसरे अस्माकं सहयोगी गवीश द्विवेदी अयोध्यायां निःशुल्कगुरुकुलीयमहाविद्यालये तत्रत्येन आचार्येण सह सम्भाषितवान्। नमो नमः। अद्य वयं स्मः अयोध्याधाम्नि। अत्र श्री निःशुल्क गुरुकुल महाविद्यालये वयं स्मः। अस्माभिः सह वार्तालापाय अत्र उपस्थितः अस्ति आचार्य रामप्रकाश चौबेवर्यः महोदय। सर्वप्रथमं तु नमस्कारः, स्वागतं DD न्यूज़ कार्यक्रमे। जयतु श्रीरामः। अस्मिन् श्री निःशुल्क गुरुकुल महाविद्यालये भवतां स्वागतम्। अथ च श्रीराम जन्मभूमौ भगवतः बालस्वरूपस्य श्रीरामचन्द्रस्य प्राणप्रतिष्ठायाः कृते सर्वेषां कृते वर्धापनम्। सर्वप्रथमं वयं ज्ञातुम् इच्छामः, अथ अस्माकं दर्शकाः अपि ज्ञातुम् इच्छन्ति यत् अयोध्यायां भगवतः श्रीरामचन्द्रस्य बालस्वरूपस्य प्राणप्रतिष्ठा अधुना भविष्यति। तदवलम्ब्य संस्कृतजनेषु, संस्कृतशिक्षकेषु, संस्कृतछात्रेषु कीदृशः उत्साहः अस्ति?
भगवतः श्रीरामचन्द्रस्य बालस्वरूपस्य प्राणप्रतिष्ठायाः कर्मणि न केवलं संस्कृत अध्यापकाः परं संस्कृतछात्राः संस्कृतानुरागिणाः ततोप्यधिकम् अत्रत्याः सर्वे जनसाधारणाः अपि परम उत्सुकाः वर्तन्ते। न अद्यैव केवलं बहुवर्षात् यदा प्रभृति श्रीराम जन्मभूमेः आन्दोलनं प्रचलन् आसीत् ततः प्रभृति अद्यावधि यावत् ते सर्वे एवमेव काङ्क्षमाणाः आसन् यत् कदा भगवतः श्रीरामचन्द्रस्य भव्यमन्दिरे प्राणप्रतिष्ठा भविष्यति। भगवतः कृपयैव एतत् सर्वं भगवत्कृपैव सम्भाव्यते। अग्रे अहं प्रष्टुमिच्छामि कस्यापि मन्दिरे अत्यधिक शैत्यकारणात् अथ अधिकनिहारिकावशात् रेल विमानादिसेवाः देशे दुष्प्रभाविताः लक्ष्यन्ते। तावत् एकस्मिन् प्रकरणे DGCA इत्येतेन यात्रिकाणां विमानधावनमार्गे भोजनम् अवेक्ष्य रोषः प्रकटितः। मुम्बै विमानपत्तनम् अथ इण्डिगो एर्लैन्स् इत्येतच्च आलक्ष्य DGCA इत्येतेन दण्डः अपि उद्घोषितः अस्ति। भारतस्य तारकशत्रुञ्जयक्रीडकः रमेशबाबू प्रज्ञानन्दः पुनरपि अद्भुतं प्रदर्शनं कृतवान्। तेन टाटा स्टील् मास्टर्स् इत्याख्यान्वितायां शत्रुञ्जयप्रतियोगितायां विश्वविजेतारं जिङ्ग् लीरेन् इत्येतं पराजित्य इतिहासः सृष्टः। वस्तुतः सः अनुभविनः ग्रैण्ड् मास्टर् इत्युपाधिसमन्वितात् विश्वनाथन् आनन्द् इत्येतस्मात् पश्चात् शत्रुञ्जयक्रीडायाः इतिहासे भारतपक्षतः सर्वाधिकाङ्कान् समर्ज्य जगति प्रथमक्रमाङ्कासीनः ग्रैण्ड् मास्टर् इति जातः अस्ति। बेङ्गलूरुनगरे क्रीडितायां तृतीय 20-20 स्पर्धायां भारतेन तावत् अफ़्घानिस्तानदलं पराजितम्। सुपर ओवर इत्यस्य द्वितीये क्रमे तावत् भारतेन अफ़्घानिस्तानदलं पराजितम्। तावत् रोहित शर्मा शतधावनाङ्कान् सृष्टवान्। सः स्पर्धा पुरुषः चितङ्गतः। अथ शिवम दुबे इत्यसौ प्रतियोगिता पुरुषत्वेन प्रचितः जातः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।